मित्राणि, अद्य अहं संस्कृतपरिवेशः इति विषयं स्वीकृत्य वक्तुमिच्छामि। संस्कृतमहाविद्यालयेषु, विश्वविद्यालयेषु, महाविद्यालयानां विश्वविद्यालयानां परिसरेषु संस्कृतपरिवेशः इति विषयः। परिवेशः इत्युक्ते वातावरणं, एन्वायरन्मेंट इति यत् कथ्यते। संस्कृतव्यवहारस्य, संस्कृतभाषणस्य, संस्कृतप्रयोगस्य वातावरणं, परिवेशः तत्र भवेत् इति आशयः। यदा 1989 वर्षे संस्कृतसम्भाषणशिबिरस्य सम्भाषण आन्दोलनस्य आरम्भः अभवत्। प्रथमकार्यक्रमरूपेण संस्कृतसम्भाषणशिबिरमासीत्। सम्भाषणशिबिराणाम् आरम्भस्य षण्मासानन्तरम् अस्माभिः एतदपि चिन्तितं यत् सम्भाषणशिक्षणं भवतु विद्यालये अथवा अन्यत्र समाजे जनानां, परन्तु तत्र तु घण्टाद्वयमेव संस्कृतस्य प्रयोगः भवति, ततोपि अधिकं न भवति। तदनन्तरम् अन्यवातावरणे तिष्ठन्ति। भाषाभ्यासः सहज प्रसङ्गेषु, वास्तविक प्रसङ्गेषु अनौपचारिकरूपेण भाषायाः प्रयोगं कृत्वा भाषाभ्यासः करणीयः इति विचारः आसीत्। अपि च भाषायां प्रयोगः नाम भावानाम् अभिव्यक्तिः, विचार उपस्थापनं, विचार प्रकटनं, विचाराभिव्यक्तिः, विषयाभिव्यक्तिः प्रथमस्तरः। परन्तु अग्रिमस्तरः, प्रगतस्तरः नाम भावानाम् अभिव्यक्तिः। वस्तुतः ते भावाः के? तत्र स्नेहः, प्रीतिः, विनोदः, दुःखं, कोपः, एतादृशाः बहवः भावाः ये सन्ति ते दैनन्दिनजीवने अस्माभिः मातृभाषया अभिव्यज्यन्ते। तर्हि अस्माभिः संस्कृतेन अपि तादृशभावानां प्रकाशनस्य अभ्यासः करणीयः चेत् तां भाषाक्षमतां वयं प्राप्नुयाम इति अस्ति चेत् तर्हि तदर्थं यत्र एतादृशभावानां निर्माणं भवति तत्र भाषाप्रयोगस्य अभ्यासः कारणीयः इति। तादृशभावाभिव्यक्तिः, भावानां निर्माणं तावत् गृहे भवति। जनः गृहे अधिककालं तिष्ठति, तत्र एतादृशानां सर्वविधभावानां प्रकाशनं भवति। अतः गृहे संस्कृतव्यवहारः करणीयः इति संस्कृतगृहम् इति योजना तदा आरब्धा। तदर्थं गृहे तत्र शिक्षणकार्यक्रमः भवति स्म। एवम् अस्माकं तत्र वस्तुतः सम्भाषणशिबिरम्, अनन्तरं साप्ताहिकमेलनं, तृतीयः कार्यक्रमः संस्कृतगृहम् इति आसीत्। तद्वदेव इदानीं संस्कृतशिक्षणे शैक्षिकपरिवर्तनस्य आनयनस्य दृष्ट्या तादृशः कश्चन महत्वपूर्णः कार्यक्रमः इदानीम् अस्माभिः स्वीकरणीयः। संस्कृतमहाविद्यालयेषु, संस्कृतविश्वविद्यालयेषु, संस्कृतविभागेषु, अनुस्नातककेन्द्रेषु, संस्कृतविभागेषु तत्र संस्कृतपरिवेशनिर्माणम् इति अयं कार्यक्रमः विशेषतया चिन्तनीयः। संस्कृतकक्ष्या भवति, कक्ष्यायां संस्कृतमाध्यमेन पाठनं भवेत्, परन्तु तत्र यावानपि भाषाप्रयोगः अस्ति सः सर्वः अपि भाषाप्रयोगः विषयकेन्द्रितः, पाठकेन्द्रितः, गहनविषय चर्चाकेन्द्रितः, शास्त्रकेन्द्रितः एवं भवति। भावाभिव्यक्तेः अभ्यासः कक्ष्यायाम् अधिकं न भवेत्। तत्परन्तु परिसरे भवति। अनौपचारिकरूपेण छात्राणां परस्पर वार्तालापः भवति।
अध्यापकानां शिक्षकाणां प्राध्यापकानां परस्परम् अनौपचारिकः वार्तालापः भवति। एवमेव छात्राणाम् अध्यापकानां च परस्परं कक्ष्यातः बहिः अनौपचारिकवार्तालापः बहु भवति। एवं परिसरे छात्राः छात्रावासे भवेयुः, बहिः भवेयुः, कक्षयोः द्वयोः मध्य अन्तरसमये विरामकाले वार्तालापं कुर्युः, मिलित्वा भोजनं कुर्युः अथवा क्रीडाङ्गणे क्रीडेयुः। एवं तत्र इतस्ततः गच्छन्तः भवेयुः। तदा सर्वविधः अपि वार्तालापः छात्राणाम् अध्यापकानां परस्परं भवति। तत्र संस्कृतेन व्यवहारः भवेत् इति एतदर्थं विश्वविद्यालय परिसरे, महाविद्यालय परिसरे, संस्कृत अनुस्नातक विभाग परिसरे विशेष योजना, विशेष प्रयत्नः, तदर्थं कार्यक्रमाः भवेयुः। तर्हि एव भवति, प्रयत्नं विना न भवति। वयं जानीमः करणीयं करणीयं करणीयम् इति। करणीयम् इति कथयिता अहं प्रथमः नास्मि, इदं प्रथमतया न, बहुभ्यः वर्षेभ्यः सर्वेपि एतद् वदन्तः सन्ति। परन्तु तद् भाषणे एव तिष्ठति, क्रियायां व्यवहारे नागच्छति। क्रियायां व्यवहारे आगन्तव्यं चेत् तदर्थम् इतोपि कतिचन चिन्तनानि करणीयानि अस्माभिः। तस्य आवश्यकता विषये मया अधिकं वक्तव्यं नास्ति, यतः भाषाभ्यासः अनौपचारिकरूपेण व्यवहारेण एव भवति। कक्षायां तु नियन्त्रितव्यवहारः भवति, क्रमबद्धव्यवहारः भवति। परन्तु ततः बहिः परिसरे अनौपचारिकरूपेण, अनियन्त्रितरूपेण सर्वविधवाक्यरचनानां भावनाभिः सह प्रयोगः भवति। स्वच्छन्दतया, सहजतया, अर्थपूर्णसन्निवेशेषु आनन्देन क्रियमाणः सः व्यवहारः, सः अधिकमहत्त्वपूर्णः। तत्र अस्माभिः इदानीम् अधिकम् अवधानं करणीयम्। तर्हि तदर्थं का योजना भवितुमर्हति? प्रथमं तावत् महाविद्यालयस्य वा विश्वविद्यालयस्य वा संस्कृतविभागस्य प्रमुखं विहाय अन्तिमजनपर्यन्तम्, अन्तिमजनः इत्युक्ते छात्रः अपि भवेत्, प्रथमवर्षीय छात्रः अपि भवेत्, अथवा कर्मचारीषु चतुर्थश्रेणी कर्मचारी पर्यन्तं सर्वेषामपि प्रथमं सामूहिक निर्णयः भवेत्, सङ्कल्पः भवेत्। अत्र एतत् केवलं संस्कृत छात्राणां, संस्कृत अध्यापकानां विषयः न, कर्मचारिणाम् अपि विषयः अस्ति। संस्कृत विश्वविद्यालयेषु अथवा महाविद्यालयेषु अथवा सामान्य संस्कृत पाठशालायामपि आधुनिक विषय शिक्षकाः ये सन्ति तेषाम् अपि एषः विषयः, तेषामपि सहकारः आवश्यकः, तेषामपि सहभागः आवश्यकः। तदा एव परिसरे, महाविद्यालये, विद्यालये वा संस्कृत वातावरणं, संस्कृत परिवेशः भवितुमर्हति। अत्र सर्वेषां स्वीकृतिः आवश्यकी, सर्वेषाम् अङ्गीकारः, सर्वेषां सहमतिः, सामूहिक निर्णयः। तर्हि एकवारं सर्वैः उपविश्य एतद्विषये चर्चां कृत्वा निर्णयः स्वीकरणीयः इति प्रथमः विषयः। तं निर्णयं यदि सर्वदा वयं स्मरेम अथवा निर्णयं बलरूपेण मनसि दृढतया तिष्ठेत्, आत्मानं सर्वः अपि निर्णयेन सह, ध्येयेन सह, लक्ष्येन सह बध्नीयात्, बन्धनं कुर्यात्, स्वयं एवं आत्मानं बध्नीयात् इति यदि अस्ति तर्हि तदर्थं सङ्कल्पकार्यक्रमः अपि भवितुमर्हति। सामूहिकरूपेण सर्वे छात्राः पृथक् सङ्कल्पं कुर्युः, अध्यापकाः पृथक् सङ्कल्पं कुर्युः, कर्मचारिणः पृथक् सङ्कल्पं कुर्युः। वयं
एकवर्षाभ्यन्तरे एवम् इदानीं श्वः आरभ्य एव नाम अनुक्षणं प्रयत्नः तु पूर्णतया करणीयः, तत्क्षणं न भवेत् इति वयं स्वीकुर्मः, भवतु नाम। परन्तु ये जानन्ति ते पूर्णतया इदानीं 100% कर्तुं न शक्नुवन्ति। ये न जानन्ति ते मासत्रये षण्मासे ते घोषयन्तु अहं षण्मासाभ्यन्तरे अभ्यासं करोमि, एकवर्षाभ्यन्तरे अभ्यासं करोमि इति। ते अपि ये न शक्नुवन्ति, येषां भाषाभ्यासः नास्ति, तैः अपि उद्घोषः करणीयः, अहम् एतावता कालेन अभ्यासं कृत्वा संस्कृतेन व्यवहारं करोमि इति। तर्हि छात्राः भवन्तु, अध्यापकाः भवन्तु, कर्मचारिणः भवन्तु, ते द्वितीय उपायः सङ्कल्पः इति। तृतीयः अंशः, ये न जानन्ति तेषां कृते सम्भाषणशिक्षणस्य प्राथमिक अभ्यासः, अनन्तरं भाषाशिक्षणस्य अभ्यासः। एवम् आवर्षं यावत् पर्यन्तं सर्वे अपि संस्कृतेन वक्तुं समर्थाः भवेयुः तावत् पर्यन्तं सर्वेषामपि भाषाभ्यासस्य विविध कार्यक्रमाः चिन्तनीयाः। पृथक् पृथक् छात्राणां कृते पृथक्, अध्यापकानां कृते पृथक्, कर्मचारिणां कृते पृथक्। येषां भाषाज्ञानम् अस्ति तेषां तु अभिव्यक्तेः अभ्यासः करणीयः, येषां भाषाज्ञानमपि नास्ति अभिव्यक्तिमाध्यमेन भाषाशिक्षणं करणीयम्। एवं भिन्न भिन्न उपायाः तत्र चिन्तनीयाः। कर्मचारिणां समीपे अपि अथवा अध्यापकानां समीपे अपि आधुनिकविषय अध्यापकाः अपि ये सन्ति तेषु अपि एवं निवेदनं करणीयं यत् वयं जगतः कृते संस्कृतं पाठयामः, तर्हि किं विश्वविद्यालये विद्यमानानां कृते, अस्माकं गृहसदस्यानां कृते संस्कृतं न पाठयेम? अन्ये सर्वे लोकाः संस्कृतं पठन्ति, किं विश्वविद्यालये विद्यमानाः संस्कृतजनाः संस्कृतं न पठेयुः? पठनीयम् इति एवं तर्कमपि दत्त्वा तेषु अपि निवेदनं करणीयं यत् भवद्भिरपि निश्चित अवधौ एवं संस्कृताभ्यासः करणीयः। यतः वयं संस्कृतपोषिताः स्मः, संस्कृतकारणेन अस्माकं जीवनं भवति, वयमपि संस्कृताय जीवने किञ्चित् कुर्याम। अतः न्यूनातिन्यूनम् एतावत् अस्माभिः करणीयम् इति सर्वैः वक्तव्यम्। एषः अस्माकं निष्ठायाः, श्रद्धायाः, भक्तेः विषयः, संस्कृतप्रेम्णः विषयः। संस्कृतमहाविद्यालये, संस्कृतविश्वविद्यालये संस्कृतपरिवेशः नास्ति, संस्कृतव्यवहारः नास्ति चेत् अन्यत्र कुत्र भवेत्? अन्यत्र अपेक्षामेव कर्तुं न शक्नुमः। अतः प्रथमसोपानरूपेण अस्माभिः संस्कृतपरिवेशनिर्माणं करणीयं संस्कृतमहाविद्यालये, विश्वविद्यालये, संस्कृतविभागे च इति। यदि वयं तत् न कुर्मः तत्र आगन्तॄणां छात्राणां कृते वयम् अन्यायं कुर्मः। अस्माकम् अपेक्षा अस्ति सर्वः अपि छात्रः संस्कृतपरिवेशे वर्धेत। यदि सः छात्रः संस्कृतपरिवेशे भवति तर्हि एव छात्रस्य संस्कृतभाषाभ्यासः भवति, अन्यथा न भवति। अपि च यदि संस्कृतविश्वविद्यालये, संस्कृतमहाविद्यालये, संस्कृतविभागे च अहं वारं वारं त्रयाणामपि पुनः पुनः उल्लेखं करोमि। अनुस्नातकविभागः, संस्कृतविश्वविद्यालय परिसरः, संस्कृतमहाविद्यालय परिसरः, त्रिषु अपि प्राध्यापकाः शुद्धया भाषया व्यवहारं कुर्वन्ति चेत् तां शुद्धां भाषां श्रावं छात्राणां भाषा अपि शुद्धा भवति। अन्यथा छात्राणां भाषा कदापि शुद्धा न भवति। अनन्तरं वयं प्राध्यापकाः छात्रान् तर्जयामः भवतः भाषा शुद्धा नास्ति इति। वयं छात्रं शुद्धां भाषां पुनः पुनः श्रावयामः चेत्, सरलां भाषां श्रावयामः चेत् तां सरलां भाषां श्रावं श्रुत्वा छात्राः अपि सरलतया, शुद्धतया, सुन्दरतया संस्कृतेन व्यवहारसमर्थाः भवेयुः। तर्हि तदर्थमपि परिवेशनिर्माणं करणीयम्। तर्हि एवं महाविद्यालये, विश्वविद्यालये, विभागे च संस्कृतपरिवेशः अस्ति, तस्य परिणामः कक्षायामपि भवति। कक्षायामपि सर्वे
तत्र सहजतया संस्कृतमाध्यमेन अध्ययनम् अध्यापनम् उभयमपि करिष्यन्ति। किञ्च संस्कृतेतरविषयाध्यापकाः संस्कृतेन न पाठयन्ति इति क्वचित् आक्षेपः भवति। संस्कृतविषयाध्यापकाः प्रथमं संस्कृतेन पाठयन्तु, तदा अन्येपि आरम्भं कुर्वन्ति, अन्येषामपि एतद् भवति। एवं प्रकारेण एतद् अस्माकं सर्वेषां कर्तव्यं। वयं यदा कदापि छात्राः अन्येषाम् उपरि दोषारोपणं वयं न कुर्याम। छात्राः कदाचित् वदन्ति अस्माकम् अध्यापकाः प्राध्यापकाः संस्कृतेन न पाठयन्ति, कथम् अस्माकम् अभ्यासः भवति। एतत् छात्राणां दुःखं। प्राध्यापकान् पृच्छामश्चेत् छात्राणां स्तरः नास्ति, ते केवलं प्रमाणपत्रार्थम् आगच्छन्ति अत्र पठितुं न इति। प्राध्यापकाः छात्रान् दूषयन्ति। कुलपति समीपे वार्तालापं करोमि चेत्, प्राचार्य समीपे वार्तालापं करोमि चेत् ते वदन्ति किं कुर्मः भो, अत्र आधुनिकविषये शिक्षकाः अपि सन्ति, ते तु संस्कृतं न जानन्ति, ते संस्कृतेन न पाठयन्ति। पूर्वम् एवं नियुक्तयः अभवन् यत् ये संस्कृतमपि न जानन्ति, संस्कृतप्रमाणपत्राणि सन्ति, तादृशानां नियुक्तिं कृतवन्तः। ते तु इदानीं संस्कृतमेव न जानन्ति, संस्कृतं ते तु इदानीं प्राध्यापकाः सन्ति, कथं वयं संस्कृतमाध्यमम् आनयामः, आनेतुं न कष्टमस्ति, शनैः शनैः भविष्यति इति वैस् चान्सलर्स् वदन्ति। तर्हि केषां दोषः? छात्रान् पृच्छामश्चेत् प्राध्यापकाः न, प्राध्यापकान् पृच्छामश्चेत् छात्राः, कुलपतिं पृच्छामश्चेत् न अत्र संस्कृतेतरविषये शिक्षकाः सन्ति, अतः न शक्यते। तर्हि किम् अनन्तकालपर्यन्तम् एवमेव स्थास्यति? संस्कृतस्य भाग्यं नास्ति? संस्कृतमहाविद्यालये संस्कृतविश्वविद्यालये अपि संस्कृतव्यवहारः भवेत् इति स्थितेः भाग्यमेव नास्ति, अस्माकं ललाटलिखितं नास्ति। एतद् नैव, एवं भवितुं न शक्यते। अस्माभिः एतद् नाङ्गीकरणीयं, केनापि एतद् नाङ्गीकरणीयम्। अस्माभिः परिस्थितेः परिवर्तनाय प्रयत्नः करणीयः। अतः एकः एव उपायः, सर्वैः अस्माभिः मिलित्वा सङ्कल्पः करणीयः। तथा च प्रतिमासम् एतस्य रिव्यू भवेत्, अवलोकनं भवेत्। सर्वैः मिलित्वा प्रतिमासं न चेदपि द्वित्रमासेषु एकवारं वा वर्षे द्वित्रवारं कतिचन वारम् एतद्विषये अवलोकनं भवेत्। क्रियान्वयनं भवति उत न, के कुर्वन्ति के न कुर्वन्ति, केषां साहाय्यम् आवश्यकं, तदर्थं किं सामग्री निर्माणं करणीयं वा, पाठव्यवस्था करणीया वा, एवं प्रकारेण तस्य निश्चयः कर्तव्यः। आवश्यकं चेत् छात्रेभ्यः एतदर्थमेव आरम्भे द्वित्राणि वर्षाणि यावत् पर्यन्तं सर्वः व्यवहारः एतन्मध्ये न आगच्छति, सम्पूर्ण संस्कृत परिवेश निर्माणं यावत् न भवति, तावत् पर्यन्तं छात्राणां कृते एतदर्थमेव 5 अङ्कानां 10 अङ्कानां व्यवस्थां करोतु। प्राध्यापकानामपि मूल्याङ्कनाय तेषां किमपि स्कोर् इत्यादि भवति किल, तेषामपि प्रगतेः विकासस्य किमपि मापदण्डाः भवन्ति, तत्र अपि एतं विषयं योजयतु। यत्किमपि कृत्वा परन्तु एतत् परिवेश निर्माणं करणीयं, संस्कृतव्यवहारः अस्माभिः आनेतव्यः। एवं बहवः उपायाः भवितुमर्हन्ति। एतदर्थं पृच्छा करणीया, वारं वारं पृच्छा करणीया। यदि अन्यभाषया व्यवहारं कुर्वन्तः दृश्यन्ते तदा अस्माभिः स्नेहेन विनयेन प्रेम्णा ते स्मारणीयाः। एवं अपि च तत्र ज्येष्ठैः, ज्येष्ठछात्रैः, ज्येष्ठप्राध्यापकैः, ज्येष्ठ अधिकारिभिः योग्यम् उदाहरणं प्रस्तूयते चेत्, तत्र आदर्शः उपस्थाप्यते चेत्, ज्येष्ठाः यदि आङ्ग्लभाषायां कथ्यते किल रोल् मॉडेल् इति, आदर्शभूताः भवन्ति चेत् तदा अन्ये अपि सर्वे अनुसरणं कुर्वन्ति। तत्त्वशः सर्वे इदानीम् अङ्गीकुर्वन्ति एतं विषयं, परन्तु केवलं तत् व्यवहारे आनेतव्यं। तदर्थम् अस्माकं सर्वेषां प्रयत्नः भवेत्। एवं एकवर्षाभ्यन्तरे अस्माभिः अग्रिम एकवर्षावधौ एकवर्षाभ्यन्तरे सर्वस्यापि संस्कृत महाविद्यालयस्य विश्वविद्यालयस्य संस्कृत अनुस्नातक विभागस्य
ಸಂಸ್ಕೃತ ಪರಿವೇಶ ನಿರ್ಮಾಣ ಕಾರ್ಯಂ ಲಕ್ಷ್ಯತ್ವೇನ ಸ್ವೀಕರಣೀಯಂ. ತದರ್ಥಂ ಅನ್ಯೇಪಿ ಬಹವಃ ಉಪಾಯಾಃ ಭವಿತುಮರ್ಹಂತಿ. ಯತ್ರ ಅವಶ್ಯಕತಾ ಅಸ್ತಿ ಭವಂತಃ ಸೂಚಯಂತು. ಅಹಂ ಭವದ್ಭಿಃ ಸಹ ಚರ್ಚಾರ್ಥಮಪಿ ವಿಚಾರ ವಿನಿಮಯಾರ್ಥಂ ಅಹಂ ಭವಿಷ್ಯಾಮಿ. ಭವಂತಃ ಅಪಿ ಚಿಂತಯಿತುಂ ಶಕ್ನುವಂತಿ ಏತದ್ವಿಷಯೇ ಕಿಂ ಕಿಂ ಕರಣೀಯಂ ಇತಿ. ಪ್ರತಿ ಪರಿಸರಂ ಪ್ರತಿ ಮಹಾವಿದ್ಯಾಲಯಂ ಪ್ರತಿ ವಿಶ್ವವಿದ್ಯಾಲಯಂ ಪರಿಸ್ಥಿತಿ ವಾತಾವರಣಂ ಭಿನ್ನಂ ಭಿನ್ನಂ ಇತಿ ಕಾರಣೇನ ತದನುಗುಣಂ ತತ್ತತ್ ಪರಿಸರಾನುಗುಣಂ ತತ್ತತ್ ವಿಶ್ವವಿದ್ಯಾಲಯಾನುಗುಣಂ ಕಾರ್ಯಕ್ರಮಾಃ ಚಿಂತನೀಯಾಃ ಯೋಜನಾ ಚಿಂತನೀಯ. ಪರಂತು ಸರ್ವಮಪಿ ಕೃತ್ವಾ ಸರ್ವಾಣಿ ಅಪಿ ಕಷ್ಟಾನಿ ಸೋಢ್ವಾ ಅಸ್ಮಾಭಿಃ ಸಂಸ್ಕೃತ ಪರಿವೇಶ ನಿರ್ಮಾಣಂ ಕರಣೀಯಂ. ಸಂಸ್ಕೃತಸ್ಯ ಅಸ್ತಿತ್ವಸ್ಯ ಪ್ರಶ್ನಃ ಏಷಃ. ಭಾಷಾರೂಪೇಣ ವಿಕಾಸಸ್ಯ ಪ್ರಶ್ನಃ ಏಷಃ. ಸಂಸ್ಕೃತ ಛಾತ್ರಾಣಾಂ ಭವಿಷ್ಯಸ್ಯ ಪ್ರಶ್ನಃ. ಸಂಸ್ಕೃತ ಶಿಕ್ಷಣಸ್ಯ ಭವಿಷ್ಯಸ್ಯ ಪ್ರಶ್ನಃ ಏಷಃ. ಅತಃ ವಯಂ ನಿಶ್ಚಯೇನ ಸಂಸ್ಕೃತ ಪರಿವೇಶ ನಿರ್ಮಾಣಂ ಕುರ್ಮಃ ಇತಿ ಸಂಕಲ್ಪೇನ ಕಾರ್ಯಾರಂಭಂ ಕುರ್ಮಃ ಇತಿ ಶಂ. ನಮಸ್ತೆ.